सर्वं वेदात् प्रसिद्ध्यते इति मनोक्तिमनुसृत्य समेषां वैज्ञानिकांशानाम् आकरः वेदः इति निर्विवादम्। प्रकृते अस्मिन् अवसरे विश्ववैदिकविज्ञानसम्मेलने वैदिकं वृष्टिविज्ञानं यथामति किञ्चिदिव उपपादयामि। तत्र ऋषु सेचने इति धातोः स्त्रियाङ्क्तिनि इति सूत्रेण तिनि प्रत्यये सति निष्पन्नोऽयं वृष्टिशब्दः वर्षणक्रियां बोधयति। वृष्टिर्नाम पुरोवातादिसाध्यः मेघाधारकः जलोत्पादकक्रियाविशेषः। सा च सामान्यवृष्टि महावृष्टि आसार शीकररूपेण भिद्यते। जलबिन्दुसम्पातरूपः सामान्यवृष्टिरिति, जलाधारसम्पातरूपः महावृष्टिरिति, धारायुक्तवेगवृष्टिः आसारः इति, वातादिप्रेरितजलकणरूपः शीकरः इति भिद्यते। वृष्टिर्वर्षं तद्विघाते अवग्रहावग्रहौ समौ धारा संपात आसारः शीकरोऽम्बुकणा स्मृताः इति अवरघोषवाक्यम्। यद्यपि तैत्तिरीयश्रुतौ आपो वै वृष्टिः इति वृष्टेः अभ्रूपत्वं प्रतिपादितम्। वृष्टेः अभुत्पत्तौ सन्निहितकारणत्वेन अभूतरूपत्वेन उपचरितुं शक्यत्वात् कृष्णयजुर्वेदीये एतद्वै वृष्ट्यै रूपम् इत्यादिना पुरोवातादीनां वृष्टिरूपत्वम् अभिधानम्। तदपि पुरोवातादीनां तेषाम् अन्तरङ्गसाधनत्वं वृष्टौ अभिप्रैति। तथा च मेघाधारकः अविच्छिन्न सतत जलबिन्दुरूपः अविच्छिन्न जलधारा संपातरूपो वा वृष्टिः इति फलितम्। तथा भूतं वृष्टिजलं कथमायाति, कथं वृष्टिः सम्पद्यते इति जिज्ञासायां सूर्यरश्मयः एवं मेघम् उत्पादयन्ति इति अवगम्यते। तत्र वायुपुराणे वृष्ट्युत्पत्ति प्रकारः वर्तते। तत्र सूर्यः किरणजाले न वायुयुक्तेन सर्वशः जगतो जलमादत्ते कृत्स्नस्य द्विदशत्तमाः आदित्यपीतं सूर्याग्नेः सोमं संक्रमते जलं नाडीभिर्वायुयुक्ताभिः लोकाधानं प्रवर्तते इति। तैत्तिरीयश्रुतौ प्रश्नोत्तराभ्याम् अयमेव विषयः निरूपयिष्यते। क्वे मा आपो निविशन्ते यदितो यान्ति सम्प्रति काला अप्सु निविशन्ते आपः सूर्ये समाहिताः अभ्राण्यवः प्रपद्यन्ते इति। घर्मकाले अतितीक्ष्णैः सूर्यकिरणैः सर्वत्र जलाभावो दृश्यते। एवं सर्वत्र आपः सूर्यरश्मिभिः शोष्यमानाः प्राणिभिः दृश्यन्ते। भूमौ वर्तमानाः आपः याः सन्ति ताः घर्मकाले भूमेः यान्ति, अत एव जलशोषः। तदानीम् इमाः आपः क्व निविशन्ते, आसाम् अपाम् आधारभूतः कः इति प्रश्नस्य आशयः। तदानीं समाधीयते आपः सूर्ये समाहिताः अभ्राण्यवः प्रपद्यन्ते इति। भूमिष्ठाः आपः रश्मिद्वारा सूर्यमण्डले तिष्ठन्ति। तेभ्यः सूर्यरश्मिभ्यः सकाशात् अभ्राणि जलं प्राप्नुवन्ति। यतो हि सूर्यरश्मयः स्वनिष्ठं जलं धूमज्योतिर्मरुतां सहयोगेन भूमौ अभ्राकारम् आपादयन्ति। अतो अभ्रस्य रश्मिगताः आपः एव उत्पत्तिकारणम् आधारश्च। अतश्च याः आपः दृश्यन्ते ताः सर्वाः अपि रश्मिद्वारा सूर्ये समाहिताः भवन्ति। तैत्तिरीयश्रुतौ अन्यत्रापि सूर्येव स्वकिरणजालैः भूमिगतं जलं समाहृत्य पुनः प्राप्तावसरे मेघेभ्यः सम्प्रयच्छति इति प्रतिपद्यते। याभिरादित्यस्तपति रश्मिभिस्ताभ्यः पर्जन्यो वर्षति इति। तथा च श्रुतिस्मृतिवाक्यैश्च भूमिगतजलस्य सिद्धरूपस्य वा परिणामरूपमेव जलम् उत्पद्यते। अयम् आशयः वृष्टिजलं सिद्धरूपस्यैव परिणामः, न तु अपूर्वं जलं मेघेषु जायते। विद्यमानमेव जलं पुनर्नवं भूत्वा वृष्टिद्वारा प्रत्यागच्छति इति सुदृढम् अवगम्यते। एवञ्च सूर्यरश्मयः उक्तरीत्या मेघम् उत्पादयन्ति इति भूमिजलस्यैव परिणामः वृष्टिजलम् इति सिद्ध्यति। अयमेवार्थः वायुपुराणे प्रपञ्चितः। एवमुत्क्षिप्यते चैव पतते च पुनर्जलं नानाप्रकारमुदकं तदेव परिवर्तते इति। हस्ती यथा करेण तोयं संगृह्णाति तथा इमे सूर्यरश्मयः भूतलात् आपः स्वीकुर्वन्ति। हस्ती समुद्रादादाय करेण जलमीप्सितं दद्यात् घनाय तद्दद्यात् वातेन प्रेरितो घनः इति। परन्तु तत्र भूमिगतजलस्य आदानप्रदानाभ्यां किं तादृशं विशिष्टं प्रयोजनं भवति इति संशयो जागर्ति। तत्र ब्रह्मवैवर्तपुराणे सूर्याद्धिजायते तोयं तोयात् सस्यानि शाखिनः
तेभ्योन्नानि फलान्येव तेभ्यो जीवन्ति जीविनः सूर्यग्रस्तं च नीरं च काले तस्मात् समुद्भवः सूर्यो मेघादयः सर्वे विधात्रा ते निरूपिताः इति श्रीकृष्ण जन्मखण्डे निरूपितम्। तत्र समुचितकाले क्षेत्रेषु यथोचित जलप्रदानम् एवमेव भूमेः यावत् जलं स्वीकृतं तस्य जलस्य सहस्राधिकगुणवृद्ध्या प्रदानं च भवति इत्यादीनि प्रधानानि प्रयोजनानि निरूपयितुं शक्यानि भवन्ति। तदा हि श्रूयते कालिदासस्य वचः सहस्रगुणमुत्स्रष्टुम् आदत्ते हि रसं रविः इति। अतः पूर्वसिद्धमेव जलं शुद्धं नवञ्च भूत्वा सहस्राधिकगुणवत्तया वृष्ट्या पुनः भूमिमाप्नोति इति विशेषः। स्थाने स्थाने पृथिव्यां च काले काले यथोचितम् ईशेच्छया आविर्भूतं च न भवेत् प्रतिबन्धकम्। अयं श्लोकः अपि ब्रह्मवैवर्तपुराणे श्रीकृष्णजन्मखण्डे वर्तते। तत्र वृष्टिजलोत्पत्तौ कानि साधकानि भवन्ति निरूपकानि कानि भवन्ति इति चेत् वृष्टेर्निदानानि कानि इति चेत् तैत्तिरीयश्रुत्या वृष्टिजलोत्पत्तेः चत्वारि अन्तरङ्गसाधनानि तु भवन्ति इति अवगम्यते। तत्र चत्वारि वा अपागं रूपाणि मेघो विद्युत् स्तनयित्नुर्वृष्टिः तान्येवावरुन्धे इति। आरुणकेतुक अग्निचयन प्रकरणे अभिष्टकानाम् उपधानार्थम् अपां ग्रहणविधौ इमानि वाक्यानि श्रूयन्ते। अत्र अपागं रूपाणि इत्यत्र अपां निरूपकानि इत्ययम् अर्थः व्याख्यातः। तथा च मेघः विद्युत् स्तनयित्नुः वृष्टिः इत्येतानि चत्वारि वृष्टिजलोत्पत्तेः निरूपकानि अन्तरङ्गसाधनानि भवन्ति। तानि स्थानानि क्रमशः किञ्चिदिव निरूप्यन्ते। मेघः मेघसेचने इत्यस्मात् धातोः निष्पन्नोऽयं मेघशब्दः। मेघधातोः नन्दिग्रहिपचादिभ्यो लिण्यतः इति सूत्रेण अच्प्रत्ययः। ततः न्यङ्क्वादीनां च इति सूत्रेण कुत्वं मेघः इति सिद्ध्यति। तथा च स्मृतिः मेघनाच्च मिहेर्धातोः मेघत्वं वर्षे जयन्ति च न भ्रश्यन्ति यतस्त्वापः तदभ्रं कवयो विदुः इति। मेघस्य क्रिया वर्षणमेव। तथा च पर्जन्यो वर्षुको भवति वर्षा पर्जन्यः इति च पर्जन्यः मेघशब्दोऽपि निरुक्तादितः पर्जन्यशब्दः मेघार्थकः इत्यवगम्यते। तथा च मेघः स्वोत्पादकवृष्टिक्रियाकर्तृत्वेन अपां निरूपको भवति। मेघेषु त्रैविध्यं वर्धते। तत्र वायुपुराणे मेघानां पुनरुत्पत्तिस्त्रिविधा योनिरुच्यते आग्नेया ब्रह्मजाश्चैव पक्षजाश्च पृथक्विधाः इति। त्रिधा गणाः समाख्याताः तेषां वक्ष्यामि सम्भवम्। तत्र आदौ आग्नेयमेघानां लक्षणं किञ्चिदिव उच्यते। आग्नेयास्त्वर्णजाः प्रोक्ताः तेषां तस्मात् प्रवर्तनं शीतदुर्दिन वाताजे स्वगुणास्ते व्यवस्थिताः महिषाश्च वराहाश्च मत्तमातङ्गगामिनः भूत्वा धरणिमभ्येत्य विचरन्ति रमन्ति च जीमूतानाम ते मेघाः एतेभ्यो जीवसम्भवाः इति। तत्र त्रैविध्येषु मेघभेदेषु आग्नेयमेघः समुद्रात् समुत्पद्यते। तस्य मेघस्य गुणास्तावतु शैत्यं मेघाच्छन्नत्वं वातप्रयुक्तत्वं च भवन्ति। आग्नेयमेघावरणेन महिषाः वराहश्च भूमौ स्वेच्छया विचरन्ति। जीमूताः नाम मेघाः एतेभ्यो आग्नेयेभ्यो उत्पद्यन्ते अवान्तरभेदेन। एतेषां मेघानां लक्षणं तु विद्युतः अभावः विलम्बनं मूकत्वं च भवति। तत्र जलप्रवाहस्य वशाः भवन्ति। अयमाशयः जीमूतमेघावर्णेन घनगर्जनरहिता एवं तडिदभावा वृष्टिर्भवति इति। कोशदूरात् आकाशात् उत्पद्यते इयं वृष्टिः। आग्नेयगर्भजीमूतमेघावर्णविषयम् एतत्। अनन्तरं द्वितीयः ब्रह्मजः इति। ब्रह्मजानाम ते मेघाः ब्रह्मनिश्वाससम्भवाः ते हि विद्युद्गुणोपेताः स्वनयन्ति स्वनप्रियाः तेषां शब्दप्रणादेन भूमिस्वाङ्गरुहोद्गमा ते स्वीयं प्रीतिमासक्ता भूतानां जीवितोद्भवा इति। ब्रह्मणः निश्वासात् उत्पद्यन्ते इति ब्रह्मजाः मेघाः। स्वनम् अधिकं भवति, घनगर्जनमपि अधिकं भवति। एतेषां ब्रह्मजमेघावर्णेन भूमौ वृक्षादीनाम् अंकुरोद्गमनं भवति। जीवानाम् उद्भवाय इमे मेघाः सहकुर्वते इति इमान् मेघान् भूमिरपि स्निह्यति। इमे मेघाः प्रवहनामकं वायुमाश्रयन्ति। एतेभ्यः ब्रह्मजमेघेभ्यः
योजनदूरात् आकाशात् वृष्टिरुत्पद्यते अतः धारापन्ना वृष्टिर्भवति इति एतेषां ब्रह्मजमेघानां विशेषः। त्रिविधेषु अंतिमः पक्षजः मेघः। पुष्करावर्तकानां ये मेघाः पक्षसंभवाः शक्रेण पक्षच्छिन्नाये पर्वतानां बहुजसां कामगानां प्रवृद्धानां भूतानां शिवमिच्छतां पुष्करानाम ते मेघाः बृहन्तस्तोयमत्सराः इति। पुष्करावर्तकाः मेघाः पक्षजाः भवन्ति। पुराकाले पर्वतानां सञ्चारः स्वेच्छया आसीत्। पक्षसहायात् ते पर्वताः उदडयन्त। तदानीम् इन्द्रः पक्षच्छेदनम् अकरोत्। ततः पक्षेभ्यः उत्पन्नाः मेघाः पक्षजाः पुष्करावर्तकाः बृहन्तः मेघाः जलाधिक्येन मत्सराः भवन्ति। कामरूपाः घोराश्च भवन्ति। कल्पान्ते वर्षन्ति इमे मेघाः अति विरलाः भवन्ति। संवर्ताग्नेः नाम प्रलयाग्नेः नियामकाः भवन्ति। तत्र महान्यासे संवर्ताग्नितदिप्रदीप्त कनक प्रस्पद्धितेजोमयम् इति शिवस्य रूपं वर्णितं। नाम तत्र संवर्ताग्निः उत्पद्यते प्रलयकाले। तस्य संवर्ताग्नेः नियामकाः इमे पुष्करावर्तकाः मेघाः भवन्ति। तादृशाः कल्पान्ते एव इमे मेघाः वर्षन्ति। इमे युगान्ते महावृष्टिं वर्षन्ति। क्वचित् श्रूयते आवर्तो निर्जलो मेघः संवर्तश्च बहूदकः पुष्करो दुष्करजलो द्रोणः सम्यक् प्रपूरकः इति। तथा च इमे पुष्करावर्तकाः मेघाः परमिति वायुम् आश्रयन्ते। इतः पूर्वं तावत् प्रवहम्, इमे तावत् परम्। एवञ्च वृष्टिजलोत्पत्तिनिरूपकेषु साधनेषु चतुर्षु आन्तरङ्गिकेषु स्मृत्याधारेण मेघस्य वृष्टिसाधनत्वम् अवान्तरभेदपुरस्सरं निरूपितम्। एतावत्पर्यन्तम्। यद्यपि धूमज्योतिः सलिलं मरुत् एते मिलित्वा मेघाकारं प्राप्नुवन्ति। उक्तं च कालिदासेन धूमज्योतिः सलिलमरुतां सन्निपातः क्व मेघः इति। स च मेघः जलविमोचनाय सूर्यरश्मिद्वारा जलं स्वस्मिन् बिभर्ति इति जलमुक् अभ्रम् अम्बुभृतु जलदः इति नामभिः कथ्यते। एवञ्च मेघः वृष्टिक्रियायाः आधारत्वेन तत्कर्तृत्वेन च जलोत्पत्तये अन्तरङ्गसाधनत्वं भजते। चतुर्षु अपां स्थानेषु द्वितीया विद्युत्। एतावत्पर्यन्तं मेघः प्रथम तत्र अवान्तरभेदाः उक्ताः। इदानीं तावत् चत्वारि वा अपागुं रूपाणि इत्यत्र द्वितीयविषयः विद्युत्। तत्र मेघगर्भिता मेघान्तर्वर्तिनी सूर्यतेजोरूपा शक्यात्मिका विद्युत्। विद्युतश्च वृष्टिहेतुत्वम् अन्यत्र तैत्तिरीयश्रुतौ ज्ञायते। तथा हि वाश्रेव विद्युन्विमाति वत्सन्नमातासि शक्ति यदेषा वृष्टिरसर्जी। यदा मरुतां सम्बन्धिनी वृष्टिः असर्जी स्रष्टा भवति तदा गर्जनसहिता विद्युत् मरुतः प्रति वाश्रेवं शब्दं कुर्वतीव प्रतिभाति। मरुद्भिः सह सम्बध्यते च। तत्र दृष्टान्तः यथा प्रस्रवन्ती गौः वत्सं प्रतिकुर्वाणा मनुष्यैः अवलोक्यते तेन वत्सेन सम्बध्यते तद्वत् इयं विद्युदपि। अत्र च गर्जनसहितायाः विद्युतः वृष्टिहेतुत्वं सिद्ध्यति। किञ्च विद्युतः शक्यात्मकत्वात् शक्तिविहीनस्य मेघस्य वृष्टिकर्तृत्व असम्भवादपि विद्युतः जलोत्पादकत्वं सिद्ध्यति। अपि च यदि वयं परिशीलयामः सर्वदा विद्युतः वर्णम् एकमेव न भवति। विद्युति भेदाः सन्ति। प्रत्येकं विद्युद्वर्णं भेदमाश्रित्य फलभेदोऽपि भिद्यते। वैयाकरणसिद्धान्तकौमुद्यां तत्र कारकप्रकरणस्य चतुर्थी सम्प्रदाने इति सूत्रव्याख्याने तत्र अयं विषयः उदाहृतः। कथमिति चेत् वाताय कपिला विद्युत् आतपाय अतिलोहिनी पीता वर्षाय विज्ञेया दुर्भिक्षाय सिता भवेत्। अद्य मया तावत् सिता एव दृष्टा। अद्य वृष्टिः आगता, सिता एव दृष्टा। तर्हि कपिला विद्युत् बृहते वाताय कल्पते। अतिरिक्ता विद्युत् तावत् सूर्यप्रकाशाय कल्पते। इतोपि सूर्यप्रकाशः वर्धते। एवमेव पीतवर्णा महावृष्ट्यै, श्वेतवर्णा विद्युत् दुर्भिक्षाय प्रकल्पते इति। अथ तृतीयः स्तनयित्नुः। मेघान्तर्वर्ति वायुगत शब्दरूप विशेषः गर्जन विशेषः स्तनयित्नुः इति। तथा च श्रुतौ श्रूयते य एवं विद्वान् मेघे वर्षति विद्योतमाने स्तनयत्यवस्फूर्जते पवमाने वायौ इति। पवमाने सति स्तनयति वायौ गर्जनं कुर्वती सति इत्यर्थात्। किञ्च अयमपि शक्यात्मकः एव।
अत एव विद्युतः इव अस्यापि जलोत्पादकत्वं सिद्ध्यत्येव। क्वचित् तैत्तिरीये श्रूयते अभिक्रन्दस्तनयगर्भमाधा उदन्वता परिधीया रथेन अर्वाङ्गेतेन स्तनयित्नुने ह्यपो निषिञ्चन्नसुरः पितानः इति। तन्मन्त्रार्थस्तु हे अश्व सर्वतः शब्दं कुरु, मेघगर्जितमेवोच्च उच्चध्वनिं कुरु। गर्भमाधाः मेघस्य उदरे गर्भम् आदेहि। अनेन एवं ज्ञायते मेघोदरे जलप्रपूरणाय गर्जनविशेषः कश्चन अपेक्षितः इति। एवं हे वृषन् त्वमेतेन स्तनयित्नुना गर्जनवता मेघेन सह अर्वाङ्गैः अम्बरात् अभिमुखम् आगच्छ इत्युक्ते गर्जनवतो मेघस्यैव वृष्टिहेतुत्वं नान्यस्य इति अवगम्यते। अतः विद्युत् स्तनयित्नोरपि वृष्टिजलोत्पत्तौ अंतरंग साधनत्वं सिद्ध्यति। वृष्टिक्रियायाः जलोत्पत्तौ अंतरंग साधनत्वं च सिद्धमेव। अपाकं रूप मेघो विद्युत् स्तनयित्नु वृष्टिः वृष्टिरेव अपां रूपः एव वृष्टिः किल। अतः वृष्टिक्रियायाः जलोत्पत्तौ अंतरंग साधनत्वं च सिद्धमेव। वर्षणात्मक क्रियायाः साक्षात् जलोत्पत्तेः अनुभव सिद्धत्वात् तस्याः अंतरंग साधनत्व निरूपण प्रयासः अनपेक्षितः एव। अतः किंच पुरोवातोपि वृष्टिद्वारा जलोत्पत्तौ अंतरंग साधनमिति तैत्तिरीयश्रुत्या अवगम्यते। अग्निचयन प्रकरणे पुरोवात सनिरसीत्या हैतद्वै वृष्ट्यैरूपकं रूपेणैव वृष्टिमवरुन्धे इति। जलोत्पत्तेः अंतरंग साधनीभूतायाः वृष्टेः अंतरंगत्वेन मेघ विद्युत् स्तनयित्नुनामिव पुरोवातस्यापि परिगणनं यथादि भाष्यकृद्भिः। अतएव श्रूयते कारीरेष्टि प्रकरणे पुरोवात विषये प्रार्थना पुरोवातो वर्षं जिन्वरावृत् स्वाहा इति। किंच तस्मिन्नेव प्रकरणे अयं पुरोवातः मेघ विदारणं कृत्वा वर्षधाराः सम्पादयति इत्यपि अवगम्यते। मारुतमसि मरुतामोजोपां धारां भिन्धि उन्नं भय पृथिवीं भिन्दीदं दिव्यन्नभः उद्नो दिव्यस्य नो देहीशानो विसृजाधृतिम् इति। मेघेषु प्रतिबद्धानाम् अपां धारामुद्दिश्य प्रतिबन्धरूपं मेघं भिन्धि। हे पुनर्नवे पृथिवीम् उत्कर्षेण उत्क्लेदया। तदर्थं दिव्यम् आकाशवद्व्याप्तं मेघमण्डलं विदार्य च वर्षणम् अस्मभ्यं देहि। हे देवा त्वमीशानः सन्नु उदकपूर्णाहुति समानं मेघवर्षणाय विसृष्टा द्वारं कुरु इति तन्मन्त्रार्थः। एवं विध प्रार्थनानां पुरोवात विषये श्रवणात् तस्यापि अंतरंग साधनत्वं सिद्ध्यत्येव। वस्तुतः तत्र चत्वारि एव स्थानानि, तथापि अन्यत्र श्रुतौ श्रूयते इति पुरोवातस्यापि अंतरंग साधनत्वं अपां अंतरंग साधनत्वं पुरोवातस्यापि वर्तते। एतावत्पर्यन्तं वृष्टिजलोत्पत्तौ अंतरंग साधनानि निरूपितानि। एवमेव वृष्टिजलोत्पादने बहिरंग साधनान्यपि वर्तन्ते। किञ्चिदिव तेषां विषयं वदामि। तत्र तेषु सूर्यः सोमः वायुः धूमः अग्निः इत्येवमादयो मुख्याः। तत्र सूर्यः स्वकीयैः सूर्यरश्मिभिः भूमिष्ठं जलं स्वमण्डलं प्रापयति इति प्रागुदाहृतश्रुत्या एव निरूपितमेव। तथा च श्रूयते आपः सूर्ये समाहिताः इति। वायुपुराणे च सूर्यः किरणजालेन वायुवेगेन सर्वशः जगतो जलमादत्ते कृत्स्नतो द्विजसत्तमाः इति। सूर्यकिरणैः सर्वतः जलस्वीकरणार्थं वायुः सहकारी कारणं भवति इति अवगम्यते। अतएव मनुनापि भनितम् आदित्याज्जायते वृष्टिः इति। सोमः एवं आदित्यगृहीतं जलं सोमं प्राप्य चन्द्रवृद्ध्यर्थं भवति। तथा हि श्रुतिः इतस्तिक्तकं सूर्यगतं चन्द्रमसे रथं कृधि इत्यादिना इतः अग्निद्वारा द्रव्यम् आदित्यं प्राप्य जलं भूत्वा दिवि चन्द्रं भूमौ ओषधीश्च अभिवर्धयति इति। तदर्थो अवगम्यते तुहिनरूपाणां किरणानां चन्द्रजन्यत्वं च चन्द्रमसो जलधारत्वं च स्पष्टमेव। आदित्यपीतं सूर्याग्नेः सोमं संक्रमते जलं मेघाः वायुनिघातेन विसृजन्ति जलं भुवि इति वायुपुराणोक्त श्लोकः। इति प्रागुदाहृतस्मृत्या वायुपुराणोक्त्या प्रतिपादितमेव। वृष्टिजलोत्पत्तौ अन्यतमः वायुः बहिरंग साधनभूतः। वृष्ट्याः वायुरेव ईशः इति। तथा च श्रूयते वायुर्वै वृष्ट्या ईशे इति। कथमयं वायुः वृष्टिष्ठो भवति इति संशये भूतलस्थ जलस्य रश्मिभिः आदान प्रभृति
वर्षनात्मक क्रियापर्यन्तं मध्यगत सर्वव्यवहारस्य वायोः क्रियासहकारिकत्वं दृश्यते। श्रुतावेवं श्रूयते तत्र वराहवस्वतपसः विद्युन्महसो धूपजः स्वापजो गृहमेधाश्चेत्येते ये चेमेषिमि विद्विषः पर्जन्या ये चेमेषिमि विद्विषः पर्जन्याः सप्तपृथिवीमभिवर्षन्ति इति। वराहः इत्यारभ्य गृहमेधाः इत्यन्तैः षड्भिः पदैः पर्जन्य प्रवर्तकाः मरुद्गणाः उच्यन्ते। एतेषां षण्णां गणरूपत्वात् एकैकगणस्थान् बहून् विवक्षित्वा वराहवः इत्यादि बहुवचन निर्देशः। वरं श्रेष्ठं वत्सम् आह्वयति इति वराहुः ते च वराहवः। स्वयमेव तपन्ति न तु तापार्थम् अग्निम् आदित्यं वा अपेक्षन्ते इति ते स्वतपसः। विद्युत् समानं महः तेजः येषां ते विद्युन्महसः। गुग्गुलु दशांगादि द्रव्यांतरानपेक्षेन स्वशरीरगत सुगंधेनैव सर्वान् पदार्थान् धूपयन्तः वासितान् कुर्वन्तः वर्तन्ते। स्वापयः श्रुशब्दः आशुशब्दपर्यायः ततः शीघ्रव्यापिनः इत्युक्तं भवति। गृहेषु मेधारः गृहमेधाः चकारः षण्णां वायूनां समुच्चयार्थः। एवं षड्विधाः वायुगणाः एकदेशवर्तिनो निर्दिष्टाः। शिमिः कर्म कृष्यादिकं तस्य विघातकाः शिमिविद्विषः तद्विपरीताः अशिमिविद्विषः। कृष्याद्यनुकूलप्रवृत्तयो वायवः इत्यर्थः। एतैः सप्तभिः वायुगणैः प्रवर्तिताः सप्तविधाः मेघाः वृष्टिभिः अस्माभिः दृश्यमानाभिः पृथिवीम् अभिलक्ष्य वर्षन्ति इत्येषां वायूनां महिमा निराधारे अन्तरिक्षे मेघान् सम्पाद्य बहुविध जल संग्रहः यः अस्ति यस्य देशः विशेषस्य यावत् अपेक्षितं तत्र तावदेव वर्षणं यच्चास्ति स सर्वोऽपि अचिन्त्यः तन्महिमा इति दर्शयितुं तत्र मन्त्रे इति पदस्य प्रयोगः। अयं च वायुः यथा प्रवर्तकः तथा निवर्तकश्च भवति इति तैत्तिरीयश्रुत्या अवगम्यते। तत्र सामान्यतो वायुः मेघप्रवर्तकः पुरोवातरूपो वायुः मेघच्छेदनद्वारा वृष्टेः प्रवर्तकः एवं पश्चाद्वातः वृष्टेर्निवर्तकः। तथा च श्रूयते पश्चाद्वातं प्रतिमीवति पुरोवातमेव जनयति वर्षस्यावरुद्ध्यै। एवं वृक्षवायवोऽपि वृष्टिजलोत्पत्तये सहकारिणो भवन्ति। तथा च एवं वायोः वृष्टिसाधनत्वं बहिरङ्गत्वं च प्रतिपादितम्। असितवर्णा हरयः सुपर्णा मिहो वसाना दिवमुत्पतन्ति ता आववृत्रन् सदनानि कृत्वादिपृथिवी घृतैर्युज्यते इति धूमस्य मेघोत्पादकत्वं तैत्तिरीयमन्त्रेषु श्रूयते। अयं च मन्त्रः कारीरीष्टिप्रकरणे विनियुज्यते। असितवर्णाः इत्यादिना तादृशगुणोपेतः धूमः विवक्षितः। अग्निना दह्यमानाभ्यः करीरसक्तुपिण्डीभ्यः निर्गताः ये कृष्णवर्णयुक्ताः धूमाः ते दिवमुत्पतन्ति। तादृशाः धूमाः मेघनिष्पादनाय रसहरणशीलाः प्रसारित पक्षित सदृशाः पक्षिवत् उत्पवनशीलाः मेघाः रूपाः भूत्वा सूर्यमण्डलादिकम् आच्छादयन्तः धूम निष्पादिताश्च मेघाः स्व उदरेषु जलस्य स्थानानि कृत्वा इह वर्षितुम् आवृत्ताः। अनन्तरमेव पृथिवी घृतवत् क्षरद्भिः उदकैः विशेषेण क्लिद्यते। अद्यापि क्लेदनं जातं। वृष्टेः पूर्वं तत्र वायोः सञ्चारः एव नासीत् तदेव उच्यते। घृतवत् क्षरद्भिः उदकैः विशेषेण क्लिद्यते। एवंविध पर्यालोचनेन धूमस्य मेघाकारतापत्तिः स्पष्टं प्रतीयते। अग्नेः जलोत्पत्ति साधनत्वम् उपनिषत्सु स्पष्टं प्रतिपादितं। तदा हि श्रूयते तैत्तिरीयोपनिषदि अग्नेरापः इति। अग्नेः अपां सम्भूताः इति तदर्थः। एवं छान्दोग्ये अपि तत्तेजो सृजता तदपो सृजता इति। निवर्त्य निवर्तकयोः वह्निजलयोः कथं समन्वयः इति प्रश्ने सति पंचीकृतयोः दृश्यमानयोः वह्निजलयोः विरोधे सत्यपि अपंचीकृतयोः तयोः श्रुत्येक समधिगम्ययोः न विरोधः इति। तत्र वस्तुतस्तु अस्मद्देहादिषु अपि संतापाधिक्यं भवति चेत् स्वेदः उत्पद्यते। स्वेदजलोत्पत्तिः शरीरेपि भवति।
सा च जलोत्पत्ति स्वेदजलोत्पत्तिः अस्माभिः अनुभूयते च। तथा सूर्यमण्डलात् विद्युत् रूपाञ्च तेजसः वृष्टिजलोत्पत्तेः प्रतिपादितत्वाच्च पंचीकृतयोरपि वह्निजलविशेषयोः न विरोधः इत्येवम् अवगन्तव्यम्। अग्नौ प्रास्ताहुतिः सम्यक् आदित्यम् उपतिष्ठते आदित्याज्जायते वृष्टिः वृष्टेरन्नन्ततः प्रजाः इति। अग्नौ प्रक्षिप्त द्रव्यगत जलांशस्यापि धूमद्वारा मेघात्युत्पादकत्वेन अग्नेरपि वृष्टिजलोत्पत्तौ बहिरंग साधनत्वम् अंगीकर्तव्यमेव। वस्तुगत्या मेघे मेघे वह्निरपि अंतर्गततया वर्तते एव। कालिदासवचनेन स्पष्टम् अवगम्यते। इतः पूर्वमपि उक्तं धूमज्योतिर् तत्र धूमः यत्र यत्र वह्निः तत्र तत्र धूमः धूमज्योतिः सलिलमरुतां सन्निपातः क्वमेघः इति। अतो अग्नेः जलोत्पत्तौ बहिरंग साधनत्वम् अंतरंग साधनत्वं च वर्तते। यद्यपि पर्जन्यः स्वयं अवर्षयन्निव पूर्वं स्थितः एताभिः देवताभिः सम्प्रेरितः क्षणमात्रेणैव पुरोवातादि सामग्रीं सम्पाद्य सर्वदा वर्षत्येव इति फलितम्। अद्यापि दृष्टं क्षणमात्रेणैव वृष्टिः आगता, पूर्वं किमपि नासीत् तत्र। यद्यपि वेदेषु वृष्ट्युत्पादनाय अनेकाः अलौकिकोपायाः उपदिष्टाः, अधुनातने काले मेघविदारणाय लौकिकोपायाः समाश्रयन्ति, अवश्यं फलदायिनो सर्वदा न भवन्ति। यद्यपि आधुनिक मार्ग श्रौत मार्गयोः वृष्ट्युत्पादनाय विवेचित अंतरंग बहिरंग साधनानां संप्रदान प्रकारः तुल्य एव तथापि लौकिक प्रयत्नः अदृष्टरहितः पाक्षिकः फलप्रदः। श्रुत्युक्त मार्गे तु दैव सहकार सत्वात् कदाचित् फल विलम्बेपि फलोत्पत्तिः नियतेति अवगम्यते। एवञ्च एतावत् पर्यन्तं वृष्टेः स्वरूपं वृष्टिजलं सिद्धजल परिणामी वा उत अपूर्वं वा, एवमेव वृष्टिजलोत्पत्तौ अंतरंग साधनत्वम् एवं तदंतर्गत मेघ वैविध्यस्य परिशीलनम् एवमेव वृष्टिजलोत्पत्तौ बहिरंग साधन विवेचनं श्रुति स्मृत्याधारेण यथाशक्ति निरूपितम्। एतादृशं महदवकाशं दत्तवद्भ्यः कुलपतिप्रभृतिभ्यः समेभ्यश्च धन्यवादान् समर्प्य विरमामि।